अयि मे प्रेयांसः सखायः सर्वेभ्यः श्रोतृवृन्दकेभ्यः दुर्गापूजोत्सवस्य हार्दाः शुभाशयाः। स्वागतमत्र भवतां भवतीनां च संस्कृतसाप्ताहिक्याः सद्यस्के अस्मिन् अङ्के। एषा अहं निधिः झाः प्रत्यर्पयामि सविनयं विशेषाभिवादनं सर्वेभ्यः संस्कृतसमुपासकेभ्यः। प्रियाः बान्धवाः, समायान्तु कार्यक्रमस्यास्य शक्तिमयं सुन्दरं समारम्भं क्रियास्म मङ्गलाचरणेन सह। कथ्यते यत् संस्कृतसाहित्ये सुभाषितानामस्ति विशिष्टो महिमा। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम्। तदिदम् अवधारयति पुनीतत्रिपाठी। पृथिव्यां पुत्रास्ते जननी बहवः सन्ति सरला परं तेषां मध्ये विरलतरलोऽहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। अहो दिव्यं मोमुद्यन्ते नश्चेतांसि। अयि भगवद्रसरसिक प्राणभूताः, सम्प्रति वेला समायाता भवतां प्रिय प्रसंग प्रभागस्य। अत्र हि सुमधुर रसप्लावितेन वचसा सर्वान् आनन्दयति जतिन शर्मा। अयि गिरिनन्दिनि नन्दित मेदिनि विश्वविनोदिनि नन्दिनुते गिरिवरविन्ध्यशिरोधिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हे श्रुतिकण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। अहो रमणीयम्, धन्याः वयं मातुः प्रणतिम् आकर्ण्य। अयि मे प्रियाः श्रोतारः, आधुनिके अस्मिन् समाजे संस्कृतज्ञानमेव जगन्मण्डले सङ्घटमानानां वार्तानां ज्ञानमपि नितान्तमावश्यकमिति सुविदितमेव। तर्हि शृण्मः तावत् सारसंक्षिप्तां वार्ता शृङ्खलामिमाम्। नानाविधघटनाक्रमान् समादाय उपतिष्ठते सुषमा कुमारी। प्रधानमन्त्रिणा नरेन्द्रमोदिना झारखण्डस्य हजारीबागे 83,सहस्रकोट्यधिकरूप्यकात्मिकायाः बहवः परियोजनाः शुभारम्भिताः। प्रोक्तं च यत् जनजातीयसमुदायस्य सशक्तीकरणेन विना विकसितभारतस्य स्वप्नम् अपूर्णं विद्यते। प्रधानमन्त्रिणं स्वच्छ भारत मिशनस्य 10 वर्षपूर्त्यवसरे वैश्विकसङ्घटनैः शुभकामना सन्देशाः सम्प्राप्ताः। हरियाणा विधानसभीय प्रचाराभियानस्य समापनं सञ्जातं। सर्वे राजनीतिकदलानि प्रतिस्पर्धा प्राङ्गणे अहमहमात्मिकतया सहभागं कुर्वन्ति। धन्यवादाः महोदयायै। इदानीं वयं ज्ञानविज्ञान प्रभागमनुगच्छामः। इह प्रभागे पण्डित प्रवराः स्वसमुपदेशैः अस्मदीयानाम् अकिञ्चनानां ज्ञानवर्धनं पथ प्रदर्शनं च आचरन्ति। श्रोतारः आयान्तु ज्ञानविज्ञान निदर्शिन्यां प्रभागे महाजनानां प्रत्यक्ष वचनम् अवधारयामः। अद्यास्माकं सन्निधौ विद्यन्ते आचार्याः डॉक्टर जयप्रकाश नारायण महाभागाः। एतैः सह सम्पर्कयितुमहं प्रार्थयामि सहयोगिनम् अस्माकं सुरेशचन्द महाभागम्। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियतः प्रणतः स्मताम्।
प्रियाः सुरभारती समुपासकाः श्रोतृवर्याः, अतीव हर्षस्य विषयः यत् आकाशवाण्याम् अद्य अस्माभिः सह संवादाय विराजन्ते देहलीस्थे प्रतिष्ठिते जामिया मिलिया इस्लामिया विश्वविद्यालये संस्कृत विभागे विभागाध्यक्षाः डॉक्टर जयप्रकाश नारायण महोदयाः। श्रीमतां जय नारायण महोदयानां हर्षातिरेकाभिनन्दन वचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च व्याहरामि। धन्यवादः महोदयः, भवतः आगमनेन आमन्त्रणेन अहम् अत्र आगतवान्, बहु धन्यवादः। मान्यवर्याः, संवाद प्रभागे प्रथमे अंशे प्रश्नः यत् कालिदासस्य प्रसिद्धोक्तिः अर्थो हि कन्या परकीय एव, परं साम्प्रतिके काले साम्प्रतिके कवि महोदयेन घनश्याम माणिकलाल त्रिवेदी महोदयेन विरचितः ग्रन्थः यत्र समुल्लिखितः अर्थो हि पुत्रः परकीय एव। महोदयाः ज्ञातुमिच्छन्ति श्रोतृवर्याः यत् अर्थो हि पुत्रः परकीय एव इत्यस्य कः तात्पर्यः? सम्यक् प्रश्नः कृतः महोदयः। वयं जानीमः यत् कालिदासस्य प्रसिद्धम् अभिज्ञान शाकुन्तलम् पुस्तके तत् लिखितं वर्तते अर्थो हि कन्या परकीय एव, तामद्य सम्प्रेष्य परिग्रहीतुः जातोऽस्मि सद्यो विशतान्तरात्मा, चिरस्य निक्षेप मिवार्पयित्वा। बहु समीचीनम्। घनश्याम माणिकलाल त्रिवेदी महोदयः एतेन उक्ति द्वारा एव वदति यत् तत्र अर्थो हि पुत्रः परकीय एव, यतो इदानीं समाजे प्रायः पुत्रः विवाह अनन्तरं पराया इति भवन्ति, अतएव अत्र घनश्याम माणिकलाल त्रिवेदी लिखितवान्। अस्मिन् नाटके नाटककारः शान्तिलालः वर्तते। नाटककारः तु घनश्याम माणिकलाल त्रिवेदी वर्तते। सः कथायाः पात्रमाध्यमेन, पात्राणि सन्ति शान्तिलालः, शान्तिः, शरदः, शारदी च, एतेन पात्रमाध्यमेन पात्राणि सन्ति एते। अतएव तत्र पात्राणि शान्तिलालः मुख्यः पात्रः, तस्य पत्नी अस्ति शान्ति, पुनः तस्य पुत्रः अस्ति शरदः, शारदी तस्य पुत्रवधूः अस्ति। एतेन समाजे विवाह अनन्तरं पुत्रद्वारा मातुः पितुः वृद्धजनानां प्रति अनादरस्य सम्यक् चित्रणं प्रस्तौति। शान्तिलालः निसन्तानः अस्ति। शान्ति वन्ध्या शब्देन बहु पीडिता भवति। वन्ध्या नाम यस्य सन्तानो न भवति। सा महिला वन्ध्या कथ्यते, समाजे बहु तस्याः तिरस्कारः भवति। अतएव समाजे एषा दुर्भावना कथितुं शक्यते। दुर्भावना भवति, यस्याः न तस्याः तु कापि समस्या नास्ति, तस्य कोऽपि दोषः न भवति, तथापि समाजे एतादृशः दृश्यते। बहु समीचीनम्। अतः सन्तानं प्राप्त्यर्थं किमपि उपायं कर्तुं शान्तिलालं सा निवेदयति। महादेव कृपया सा गर्भवती भवति, परन्तु प्रसव समये तस्याः देहावसानं भवति। मृत्योः पूर्वमेव सा प्रतिज्ञां कारयति यत् अनन्तरं भवान् द्वितीय विवाहं न करिष्यति इति। यतो हि द्वितीयेन विवाहेन महोदयाः सन्तानेभ्यः काठिन्यं दरीदृश्यते। निश्चित रूपेण भवति, तत्र द्विधा भवति, भेदभावः भवति। अतएव पितुः द्वयोः तत्र संस्कारः दास्यति, तत्र पालनं पोषणं मातुः पितुः द्वयोः अपि स्नेहः तत्र सम्यक् रूपेण दास्यति। शान्तिलालः अपि प्रतिज्ञावचनं ददाति, शान्तिलालः तथैव करोति। पुत्र शरदम् आधुनिकी शिक्षां ददाति। प्रेम विवाह अनन्तरं तं सह सहमतिमपि ददाति। विवाह अनन्तरं पुत्रवधू शारदी स्वशुरं शान्तिलालं प्रति दुर्व्यवहारं करोति, अपशब्दं च वदति, वृद्धाश्रमं प्रति प्रेषयति। वृद्धाश्रमाः तदा समुत्पद्यन्ते तद् यदा पुत्रवधूः पुत्रीरूपेण कार्यं न करोति। यदि पुत्रीरूपेण कार्येत तर्हि समाजे वृद्धाश्रमाणाम् आवश्यकता एव न भविष्यति। आम्, समाजे किं भवति,
पुत्रः बहु व्यस्तो भवति स्वकार्ये, पुत्रवधू सम्यक् रूपेण तत्र न पश्यति, अतएव वृद्धाश्रम प्रेषयन्ति, तत्र बहु काठिन्यं भवति, पुत्र मोहः भवति, परं किं करोति, तत्र बहु कष्टेन सह जीवनं यापयति। बहु समीचीनम्। पुत्र सर्वम् आधुनिकीं शिक्षां प्राप्य प्रेम विवाहं यदा करोति, पुत्रवधू तथा व्यवहारं न करोति, अतएव अपशब्दम् अपि कथयति श्वशुरम्, सर्दः तथा न इच्छति, यतो हि सः पुत्रः अस्ति, तस्य पितां प्रति बहु सम्यक् रूपेण श्रद्धा अस्ति, परं पत्नी भयात् स किमपि कर्तुं न शक्तः अस्ति। पत्नी भयात्, यतो हि पत्नी तत्र ताडयति, यत् न तथा न करोति, अहं किमपि न तत्र श्रद्धया किमपि सेवां न करिष्यामि इति। परं तेषां वार्तालापं श्रुत्वा शान्तिलालः शृणोति यत् वृद्धाश्रमं प्रेषयति एते, तर्हि सः कथयति, भवन्तः मा चिन्तयन्तु, अहं स्वयमेव तत्र गत्वा स्वजीवनं यापनं करोमि। इदानीम् अहं चिन्तयामि यत् कथं पुत्रः एव परकीयः भवति। आम्, सम्यक् प्रतिपादितं भवता। सम्प्रति महोदयाः प्रश्नः यत् अर्थो हि पुत्रः परकीय एव इति एकाङ्की द्वारा नाटककारः कः सन्देशः दातुमिच्छति? आम् महोदय, बहु सम्यक् प्रश्नः कृतः। अर्थो हि पुत्रः परकीय एव इति एकाङ्की द्वारा नाटककारः तत्र सन्देशं दातुमिच्छति यत् वृथा एव कालिदासः लिखति यत् अर्थो हि कन्या परकीय एव। एतेन लेखनेन प्रतीयते यत् कालिदासस्य कोऽपि पुत्रः नासीत्, अतएव सः अर्थो हि कन्या परकीय एव लिखितवान्, नो चेत् सः अर्थो हि पुत्रः परकीय लिखिष्यति। साम्प्रतिके काले तस्य प्रासंगिकता न दरीदृश्यते। आमाम्, निश्चितरूपेण इदानीं किम् अस्ति, पुत्री एव पितरं तत्र पश्यति, पुत्रः तु पराया एव भवति। पुत्रः मातुः भक्तः पितृभक्तः भवति, परं विवाह अनन्तरं पत्न्याः प्रेम्णा अन्धकारः भवति, पितृजनानाम् अनादरं करोति, वृद्धाश्रमं प्रेष्यति, तेषां सम्मानं न करोति, त्यक्त्वा विदेशं गच्छति, तस्मिन् समये तेषां कृते सेवायाः आवश्यकता भवति, परं समाजे प्रायः पुत्राः स्वकार्ये निमग्नाः भवन्ति, वृद्धजनानाम् अनादरं कुर्वन्ति, तत्र तस्य वचनं न शृणोति। अतः नाटककारः सन्देशं ददाति यत् यदि पुत्रः परिचुम्बितुम् इच्छति चेत् पाषाणं चुम्बतु। सः वदति अत्र कवि, हे आत्मार्थे कुशलाः कुटुम्बधीराः, यौवने मदोद्धताश्चरे, हे अर्थे व्यवहारे च शून्यमनसः पाषाण रूपाश्च जे, हे संपूर्णा व्यसने कुमित्ररता, ये आत्मघातिनश्चरे, विजातीय रूपे रताश्च जे, स्त्री रूप लीला, अनधिकारे आत्मजातस्तु पाषाणोऽयं वरश्चरे, हे वात्सल्यानदरे पूर्णा, वाणी विवेके शून्याश्चरे, हे अवगुणागाराः जातं तजास्तु पाषाणो अयं वरश्चरे। अत्र कवि कथयति यत् पाषाणः भवति चेत् तत्र अग्निः भवति, पाषाण रूपाः आत्मघातिनः। आत्मघातिनः भवति पुत्रः, यतो हि सः न पश्यति पितरं मातरं च, सः पत्नी भक्ताः भवन्ति, अतएव प्रेम्णा सह सर्वम् अन्धरूपेण कार्यं करोति। अतएव समाजे इदानीं वृद्धाश्रमाः सन्ति, वृद्धजनाः तत्र उपेक्षिताः सन्ति, अतएव एव सन्देशः। बहु समीचीनं महोदयाः। संवाद प्रभागस्य एतस्य अन्तिमे अंशे प्रश्नः यत् शतपर्विका कथानिकायां रमायाः का भूमिका? आम्, तत्र रामलालस्य सप्तकन्यासु रमा वरिष्ठा अस्ति। शतपर्विका कथायां रमाया महत्वपूर्णा भवति। सा स्वसेवया पुत्रीं प्रति पूर्वाग्रही पितुः हृदयं परिवर्तनं कारयति। सा सप्त भगिनीषु वरिष्ठा अस्ति। यदा पिता रामलालः तत्र रुग्णः भवति तथा माता सौभाग्यवती औषधिं कृते बहिः गच्छति, तर्हि रुग्ण रामलालस्य जलं देहि इति यदा सः भार्यायाम् अपेक्ष्य ब्रूते, सौभाग्यवती नोपस्थिता। रमा पितुः शब्दं साधु शृणोति, परन्तु तत्समीपं भयात् गन्तुं नोत्सहे। परिणामं जानाति, यतो हि सः दुर्व्यवहारं करिष्यति, तथापि सः जलं ददाति, तत्र सम्यक् रूपेण सेवां करोति, पितुः हृदयं परिवर्तनं करोति। बहु समीचीनं महोदयाः। इत्येतद् विषये भवद्भिः प्रतिपादितैः वचोभिः वयं धन्याः। आकाशवाणी पक्षतः पौनः पुण्य
अन्येन हार्दाः धन्यवादाः सादरं प्रणामाः नमो नमः। अनुगृहीतोऽस्मि कार्यक्रमस्य संयोजकः डॉक्टर सुरेश चंद्र शर्मा महोदयां प्रति आभारं व्यक्तं करोमि यत् मह्यं वार्ता कृते अवसरः प्रदत्तः। आकाशवाणी प्रति अन्ये च कार्यकर्तृभ्यः कृते अहं धन्यवादान् वितरामि। जयतु संस्कृतं, जयतु भारतम्। नमो नमः। नमो नमः। अहो रम्यम्। पण्डितप्रवरेभ्यः साधुवादाः। महोदयानां वचांसि किमप्यभिनवं संस्कृतजगति साधयितुं सत्प्रेरयति सफलेत येमिति। विश्वभाषा संस्कृतस्य सेवा सकलस्यापि विश्वस्य परमं कर्तव्यं विद्यते इति सकलमपि प्रपञ्चं संस्कृतसेवार्थं प्रोत्साहयितुं प्रवर्तयितुं च अस्माभिः संस्कृतानुरागिभिः समाचरितानि कृत्यानि दृष्टान्तरूपेण समेषामुपकाराय अत्र प्रस्तूयन्ते। तदिदं प्रकाशयति अस्मदीय सहयोगी पुरुषोत्तम शर्मा। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरे गुरुवासरे द्विसाप्ताहिक दीक्षारम्भ कार्यक्रमस्य सम्पूर्तिः जाता। अत्रावसरे डिजिटल संस्कृतमिति विषयम् अवलम्ब्य विशिष्टं व्याख्यानमपि आयोजितम्। श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये सोममंगलवासरयोः सकारात्मक मानसिक स्वास्थ्यमिति विषये द्विदिवसीया संगोष्ठी आयोजिता, यत्र NTA इति राष्ट्रिय परीक्षा एजेन्सी इत्यस्य अध्यक्षः प्रोफेसर प्रदीप जोशी मुख्यातिथिः अवर्तत। हैदराबाद स्थितस्य संस्कृत परिषद 30 दिवसीय संस्कृत भाषा शिक्षण वर्गम् आयोजयति। अस्मिन् वर्गे प्रकृतिपाठाः विकृतिपाठाश्च पाठ्यन्ते। कार्यक्रमस्य पूर्तिः अस्य मासस्य 18 दिने भविष्यति। उत्तराखण्ड संस्कृत अकादम्या ऐषमः संस्कृत प्रतियोगिता अस्य मासस्य 15 दिनात् आयोजयिष्यन्ते। खण्डस्तरे, जनपदस्तरे, राज्यस्तरे च इमाः प्रतियोगिताः विद्यार्थिभ्यो भविष्यन्ति। अहो आकर्ण्य संस्कृतं जगत् धन्यतां हि वयं गताः। मे सखायः अतः परं सरल बालानामपि रुचेः ज्ञानस्य च वर्धनाय बालमनोहारिभिः कथाभिः उपस्थिता विद्यते रिङ्कू जोशी। प्रकृत्या सुरम्यं विशालं प्रकामं सरितारहारैः ललामं निकामं हिमाद्रिर्ललाटे पदे चैव सिन्धुः प्रियं भारतं सर्वथा दर्शनीयं धनानां निधानं धरायां प्रधानम् इदं भारतं देवलोकेन तुल्यं यशो यस्य शुभ्रं विदेशेषु गीतं प्रियं भारतं तत्सदा पूजनीयम्। अहो मधुरमाचरणम्। अधुना विविध भाषा ज्ञानं विना निगूढं तत्त्वं नैव अधिगन्तुं शक्यते इति कारणात् कैश्चित् अनुवादवाक्यैः भाषां शिक्षयति मुदिता वेतालः। प्रथमं वाक्यमस्ति पर्वतराज हिमालयः भारतस्य उत्तरस्यां दिशि विराजते। पहला वाक्य है पर्वतराज हिमालय भारत के उत्तर दिशा में स्थित है। मराठी में पर्वतराज हिमालय भारताच्या उत्तर दिशेत विराजमान आहे। द्वितीयं वाक्यमस्ति हिमालयः प्रहरी इव भारतं रक्षति। दूसरा वाक्य है हिमालय पहरेदार की भांति भारत की रक्षा करता है। मराठी में हिमालय पहारेकरी सारखा भारताचा सांभाळ करतो। तृतीयं वाक्यमस्ति गंगा यमुना प्रभृतयः नद्यः इतः एव प्रभवन्ति। तीसरा वाक्य है गंगा यमुना इत्यादि नदियां हिमालय से ही निकलती हैं। मराठी में गंगा यमुना इत्यादि नद्या इथूनच निघतात। महोदयायै साधुवादाः। प्रियाः मे सखायः यथाक्रमं कार्यक्रमोऽयं समाप्तिपदं सम्प्राप्तो विद्यते। निवर्तनस्य कालेऽस्मिन् भवतीनां च समुपस्थित्या नितान्तं हर्षमनुभवति। ऐक्येन भवतां समेषामपि अहं निधिजाः कार्तज्ञमाविष्कुर्वती। नवीनाङ्कं यावत् भवतः भवतीश्च प्रतीक्षन्ति सर्वानभिवन्द्य प्रतस्थे। जयतु संस्कृतं, जयतु भारतम्।